पूर्णाहुत्यर्थं पंचोपचार पूजाराधनं करिष्ये। पृथिव्यात्मने नमः समर्पयामि। आकाशात्मने नमः पुष्पाणि समर्पयामि। वायुवात्मने नमः धूपं समर्पयामि। तेजोमयात्मने नमः दीपं समर्पयामि। अमृतात्मने नमः नैवेद्यार्थं पूर्णाहुतिः। ॐ इदं फलं मया देव त्वं गृहाणहुदाशन तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। या फलिनी या फला पुष्पायाश्च पुष्पिणीः। बृहस्पतिः प्रसूतास्तानो मुञ्चन्तगं हसः स्वाहा। मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः। मधुनरकमुदोषधि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता। मधुमान्नो वनस्पतिर्मधुमागुम् सूर्यः। माध्वीर्गावो भवन्तु नः वासो ददाति सर्वदेवत्यं वैवासः। सर्वा एव देवता प्रीणाति। युवा सुवासाः परिवीत आगात् सौश्रेयान् भवति जायमानः। तन्धीराजः कवय उन्नयन्ति स्वाधयो मनसा।